ॐ अथ ऋणविमोचन नृसिंहस्तोत्रम् ध्यानम् वागीशायस्य वदने लक्ष्मीर्यस्य च वक्षसि यस्यास्ते हृदये संवित्तन्द्रसिंहमहं भजे स्तोत्रम् देवताकार्यसिद्ध्यर्थं सभास्तम्भसमुद्भवम् श्रीन्द्रसिंहं महावीरं नमामि ऋणमुक्तजे लक्ष्म्यालिङ्गितवामाङ्गं भक्तानां वरदायकम् श्रीन्द्रसिंहं महावीरं नमामि ऋणमुक्तजे आन्त्रमालाधरं शङ्खचक्राब्जायुधधारिणम् श्रीन्द्रसिंहं महावीरं नमामि ऋणमुक्तजे स्मरणात् सर्वपापघ्नङ्कद्रुजविशनाशनम् श्री नृसिंहं महावीरं नमामि ऋणमुक्तजे सिंहनादेन महता दिग्दन्ति भजनाशनम् श्री महावीरं नमामि ऋणमुक्तजे प्रह्लादवरदं श्रीशं दैत्येश्वरविदारिणम् श्रीनृसिंहं महावीरं नमामि ऋणमुक्तजे क्रूरग्रहैः पीडितानां भक्तानामभजप्रदं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तजे वेदवेदान्तजज्ञेशं ब्रह्मरुद्रादिवन्दितम् श्रीनृसिंहं महावीरं नमामि ऋणमुक्तजे इदम् पठते नित्यम् वृणमोचनसङ्गितम् अनृणे जायते सत्यो धनं शीघ्रमवाप्नुयात इति ऋणो भृणविमोचन नृसिंहस्तोत्रम् सम्पूर्णम्